वृषाभ्यां नमः ओं क्लीं तर्जनीभ्यां नमः सौः मध्यमाभ्यां नमः सौः अनामिकाभ्यां नमः क्लीं कनिष्ठिकाभ्यां नमः ऐं करतलवृषाभ्यां नमः ऐं हृदयाय नमः क्लीं शिरसे स्वाहा सौः शिखाय वषडो सौः गवजाय क्लीं नेत्रत्रयाय वषडो ऐं अस्त्राय फट भूर्भुवस्वरों ध्यानं सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनमुक्षोरुहां पाणिभ्यां मणिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थलकिरणां ध्यायेत्परामम्बिकाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैरहमित्ये विभावये भवानी ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायदाक्षीं हेमाभावीतवस्त्राङ्गरकलिसत्यं पद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तम्